हरि ओम्। श्रूयते वा? Can you hear me? Okay. We'll start shortly. Just a moment. For many people today, somehow it shows audio as not connected. I think more than half the people. So, if anybody is unable to hear, please log out and log in. Though, I don't know. They wouldn't even be able to hear this, I suppose. Okay, I think we will start and we will do a revision. Ouch. Hello. Hello. Can you hear me, Bharati? Okay. Okay, some weird issue, but we'll start and we'll see. नमस्सर्वेभ्यः। अद्य तिङन्तप्रक्रियावर्गे पञ्चमः पाठः। अद्य वयं लट्लकारे अनदन्तानाम् अङ्गानाम् अङ्गकार्यं कथं भवति इति पश्यामः। तत्रापि तृतीय पञ्चम अष्टमगणेषु यत्र अङ्गम् इकारान्तम् उकारान्तं वा अस्ति तत्र पश्यामः। Yes, show my screen. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तिङन्तप्रक्रियायाम् अस्माभिः प्रथमे सार्वधातुकखण्डे लट्लकार प्रक्रिया अधीयमाना अस्ति। सार्वधातुकेषु विशिष्य भागत्रये प्रक्रियायाः अध्ययनं कर्तुं शक्यते। आदौ गणविकरणस्य योजनं, धातोः गणविकरणस्य च योजनेन अङ्गस्य निर्माणं। तत्र दशसु गणेषु के विकरणप्रत्ययाः भवन्ति, तेषु परेषु किं कार्यं भवति इति ज्ञात्वा अन्ते त्रिविधानि अङ्गानि अस्माभिः दृष्टानि। अदन्तम् अङ्गम्, अनदन्तम् अङ्गम्, अभ्यस्तम् अङ्गम् इति। ततः प्रत्ययस्य परिवर्तनं। लट्लकारे प्रत्ययस्य परिवर्तनं कथं भवति इति ज्ञातवन्तः। तिप्तस्झि इत्यादयः प्रत्ययाः सर्वेषु लकारेषु समानरीत्या विधीयन्ते। तत्र प्रतिलकारं लकाराश्रयेण अङ्गाश्रयेण च प्रत्ययानां परिवर्तनं भवति। लट्लकारे अदन्तम् अङ्गम् अस्ति चेत् ति तः अन्ति सीथः थ मीवहमः ते इते अन्ते से इथे द्वे ए वहे महे इति प्रत्ययाः भवन्ति। इते इथे इत्यत्र अदन्तम् अङ्गम् आश्रित्य आतोङितः इत्यनेन इयादेशः, लोपो व्योर्वलि इत्यनेन तस्य यकारस्य लोपः भवति। उभयत्रापि झोन्तः इत्यनेन अन्तादेशः। आत्मनेपदे टित आत्मनेपदानां टेरे थासस्से इति सूत्राणि भवन्ति। यदि अङ्गम् अनदन्तम् अस्ति तर्हि आतोङितः इत्यनेन इयादेशः न भवति। अपि च बहुवचने आत्मनेपदेष्वनतः इत्यनेन अन्तादेशं बाधित्वा अत् इति आदेशः विधीयते। अभ्यस्तम् अङ्गम् अस्ति चेत् आत्मनेपदे यथा अनदन्त अङ्गेषु तथैव प्रत्ययाः भवन्ति। परस्मैपदे अपि प्रथमपुरुषे बहुवचने झोन्तः इति अन्तादेशं बाधित्वा अदभ्यस्तात् इत्यनेन अदादेशः भवति। एते त्रिविधाः प्रत्ययाः दृष्टाः। ततः परं
अदन्तम् अङ्गम् अस्ति चेत् प्रत्ययस्य योजने किं किं कार्यं भवति इति दृष्टवन्तः। तत्र पुनः द्विविधं कार्यं भवति, अङ्गकार्यं सन्धिकार्यं चेति। अङ्गकार्यम् अतो दीर्घो यञि, ययादौ सार्वधातुके परे अदन्तस्य अङ्गस्य दीर्घः भवति। मी वह मह वहे महे इति पञ्च ययादि सार्वधातुकप्रत्ययाः, तेषु परेषु अङ्गस्य दीर्घः भवति। अतः भवामि भवावः भवामः, एधावहे एधामहे इत्यत्र दीर्घः भवति। यत्र इकारः अस्ति इते इथे तत्र आद्गुणः इत्यनेन गुणः भवति। यत्र अकारः एकारो वा अस्ति तत्र अतो गुणे इत्यनेन पररूपं भवति। अपदान्तादकारात् गुणे परतः पररूपम् एकादेशः भवति। भ्वादि दिवादि तुदादि चुरादिगणेषु इयं प्रक्रिया भवति। तदनन्तरं प्रक्रियालेखनं केन क्रमेण करणीयम् इत्यपि ज्ञातवन्तः। आदौ मूलधातुः धातुपाठात् स्वीक्रियते, ततः तत्र इत्सम्यकवर्णाः ये सन्ति तेषां लोपः क्रियते। ततः प्राकृतिकानि कार्याणि अनैमित्तिकानि बहिर्भूतं निमित्तम् अनपेक्ष्य यानि कार्याणि भवन्ति। तत्र धात्वादेशः इत्यनेन षकारस्य सकारादेशः, नोनः इत्यनेन णकारस्य नकारः, इदितोनुं धातोः इत्यनेन नुमागमः, एतानि त्रीणि प्राकृतिकानि कार्याणि। अपि च चुरादिगणे णिच् प्रत्ययः अपि प्राकृतिकं कार्यमेव, यतोहि अत्र निमित्तं किमपि नापेक्ष्यते। धातुः चुरादिगणे अस्ति चेत् सत्यापपाशरूप वीणातूलश्लोक सेना लोमत्वच वर्मवर्ण चूर्ण चुरादिभ्यो णिच्, चुरादिगणस्य धातुभ्यः णिज् भवति। तत्र अन्यत् किमपि निमित्तं नापेक्ष्यते। अतः यत्र धातुः चुरादिगणे अस्ति तत्र णिच्चः योजनमपि अत्रैव कर्तव्यम्। चुर् चुरस्तेय इति धातुः, तत्र अकारस्य लोपे चुर् इति भवति। झटिति अत्र णिच् योज्यते। चुर् इ णिचं निमित्तीकृत्य लघुपधगुणः, पुगन्तलघुपधस्य च इत्यनेन गुणे चोरि, अस्य पुनः धातुसंज्ञा भवति सनाद्यन्ताधातवः इति। चोरि इति निजन्तात् धातोरेव लकारस्य विधानं क्रियते। मया गतवर्गे विशिष्य नोक्तं, किन्तु णिच् अपि प्राकृतिकं कार्यमेव, बहिर्भूतं निमित्तं नापेक्ष्यते। अतः णिचं योजयित्वा तदनन्तरमेव लकारस्य योजनं क्रियते। अग्रिमकार्यं लकारः। अधुना तु लट्लकारः, वर्तमाने लट् इति सूत्रेण लट्लकारः लकारप्रत्ययः योज्यते। तदनन्तरं लुङ् लङ् लृङ् इति त्रिषु लकारेषु धातोः अडागमः विधीयते। अकारः धातुः अजादिः अस्ति चेत् आडागमः विधीयते। तदनन्तरं लस्य इति अधिकारे तिप्तस्झि इत्यनेन प्रत्ययः भवति। तदनन्तरं विकरणप्रत्ययः। कर्त्रर्थे सार्वधातुके परे धातोः विकरणः। अतः आदौ तिप् प्रत्ययः, तदनन्तरमेव शबादिविकरणाः भवन्ति। तदनन्तरं विकरणनिमित्तम् अङ्गकार्यं सन्धिश्च। यथा भू इति धातुश्चेत् सार्वधातुकार्धधातुकयोः इति गुणः, एचो अयवायावः इति अवादेशः अत्र भवति। अङ्गे सिद्धे प्रत्ययस्य निर्माणं क्रियते, यतोहि प्रत्ययनिर्माणे कदाचित् अङ्गस्य अपेक्षा भवति। अङ्गं कीदृशम् इति दृष्ट्वा प्रत्ययस्य परिवर्तनं भवति। अतः आदौ अङ्गस्य निर्माणं कृत्वा तदनन्तरं प्रत्ययस्य परिवर्तनं कथं भवति इति क्रियते। तदनन्तरं प्रत्ययनिमित्तम् अङ्गकार्यं भवति। यथा अतो दीर्घो यञि इत्यादि तिङ् प्रत्यये परे अङ्गस्य यत् कार्यं भवति तत्। तदनन्तरं सन्धिकार्यम्। आद्गुणः, अतो गुणे, एचोऽयवायावः सर्वाणि वर्णकार्याणि तत्र भवन्ति। अन्ते त्रिपादीकार्याणि भवन्ति। त्रिपादी पूर्वत्रासिद्धम् इत्यनेन त्रिपादीकार्याणि असिद्धानि भवन्ति, अतः अन्ते भवेयुः। एतत् स्मर्तव्यम्। अहं पुनः पुनः वदामि, कदाचित् अत्र मध्ये अस्माभिः
अङ्गस्य निर्माणसमये प्रत्ययस्य निर्माणसमये कदाचित् त्रिपादिकार्याणि तत्र अधीतानि. So rightfully their place is at the end, but it is not a crime to do it before if it comes in a logical sequence. विशिष्य स्मरणमेव. यदि अग्रे केनापि कारणेन तस्य निमित्तं न विहन्यते तदा पूर्वमपि कदाचित् यथा अभ्यासे चर्च इति अभ्यासकार्याणि यथा क्रियन्ते तदा तत्रैव अस्माभिः अभ्यासे चर्च इत्येतत् क्रियते. पूर्वत्रा सिद्धम् इति तत् कार्यम् असिद्धं भवति. If at any point you have to choose between karyas, you should know that पूर्वत्रा सिद्धं will be asiddha, but sometimes it is not wrong if you do some karya. For example, divyati, tatra divya, tatra halicha ityanena yah dirghah, tat sutram tripadyam asti. Tripadyam yani karyaani santi. Any karya in from 8 to 1 till the end of Ashtadhyayi. Ashtamadhyayasya dvitiya tritiya chaturtha padeshu yani yani karyani uktani, yani yani sutrani santi, taihi uktani karyani tripadi karyani. अतः सामान्यतः अन्ते क्रमशः क्रियन्ते. द्वितीयपादस्य कार्यं तदनन्तरं तृतीयपादस्य तदनन्तरं चतुर्थपादस्य इति सामान्यक्रमः भवति. इदानीं गतसप्ताहे गतवर्गे गृहकार्यं दत्तमासीत्. तस्य उत्तराणि अहं गणे स्थापयामि. तत्र पश्यन्तु कृपया, यतोहि समयस्य अभावः इत्यतः सर्वेषाम् अत्र चर्चा अधुना न क्रियते. एकस्यैव प्रक्रियाम् अहं पूर्णं दर्शयामि. अन्यत् पश्यन्तु, कुत्रापि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति. चोरयामहे इति प्रश्नः. चुरस्तेये धातुः आदौ, झटिति सः चुरादिगणस्य दशमगणस्य धातुः उभयपदी सकर्मकः सेट् भवति. तत्र उपदेशे जनुनासिक इत्यनेन इत्संज्ञायां हलन्त्यम् इति तस्य लोपे चुर् इति धातुः भवति. झटिति तत्र णिच्, प्रथमं कार्यं णिच् प्रत्ययः एव. सत्यापपाश इत्यादिना सूत्रेण णिच् प्रत्ययः भवति. सो चुर् णिच्, णिचि णकारस्य चकारस्य च इत्संज्ञा लोपः. पुगन्तलघूपधस्य च इत्यनेन उकारस्य गुणः. सो चोरि इत्यस्ति. तदनन्तरं लकारः, वर्तमाने लट् इति लट्लकारः. अडागमः नास्ति लट्लकारे. लटि अकारस्य टकारस्य इत्संज्ञायां ल इति शिष्यते. तस्य स्थाने महिङ् इति प्रत्ययः. अन्तिमः उत्तमपुरुषे एकवचने तिप्तस्थि इत्यादिना महिङ् प्रत्ययः. तत्र ङकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा चोरि महि. अधुना कर्तरि शप् इत्यनेन शप् विकरणः. चोरि अ महि. तदनन्तरं शपं निमित्तीकृत्य धातोः सार्वधातुकार्धधातुकयोः इत्यनेन गुणः. चोरे अ महि. एचो अयवायावः इत्यनेन यादेशः. चोरय महि. इदम् अङ्गस्य निर्माणं. ततः प्रत्ययस्य परिवर्तनं टित आत्मनेपदानां टेरे इत्यनेन इकारस्य एकारः. चोरय महे. अतो दीर्घो यञि इत्यनेन दीर्घे चोरयामहे इति रूपं सिद्ध्यति. आत्मनेपदे उत्तमपुरुषे बहुवचनान्तं रूपम्. अन्ये केऽपि प्रश्नाः सन्ति वा गतवर्गे यत् पाठितं तत्र अथवा अभ्यासप्रश्नेषु? एकः प्रश्नः अस्ति, इस् देर् एन् ईज़ी वे टु रिमेम्बर् सूत्रा नम्बर्स् एस्पेशलि दोस् इन् द त्रिपादि? नास्ति, इत्युक्ते सुलभमार्गः इति कोऽपि नास्ति. एतत्तु अस्ति, अष्टाध्याय्याः प्रकरणानां ज्ञानं भवति चेत् किं सूत्रं कुत्र अस्ति इति रफ् ज्ञातुं शक्यते. यथा इदानीं किमपि णत्वविधायकं सूत्रमस्ति चेत् त्रिपाद्यामेव अस्ति. षत्वं त्रिपाद्याम् अस्ति. ऋत्वं, विसर्गः, हल् सन्धिः सर्वमपि त्रिपाद्याम् अस्ति. अतः तत्र प्रकरणज्ञानम् इत्युच्यते. पुष्पादीक्षितमहाभागायाः
प्रकरणनिर्देशसमन्वितः अष्टाध्यायी सूत्रपाठः इति पुस्तकमस्ति। तत्र प्रकरणानि दीयन्ते, न केवलं सूत्रं, प्रकरणम् इति भवति। सो देर् आर् प्रकरणास्, यथा स्वरसन्धिः इत्युक्ते सर्वमपि षष्ठाध्यायस्य प्रथमपादे अस्ति। उत्तरपदकार्याणि षष्ठाध्यायस्य तृतीयपादे भवन्ति। एवं rough understanding of the contours of Ashtadhyayi. Ashtadhyayi iti, it is like a city where there are lot of streets and some of them where you may get lost. Kintu yatha yatha परिचयः भवति अष्टाध्याय्याः, एतत् सूत्रम् अस्मिन् भागे अस्ति इति ज्ञानं भवति। तदर्थं किञ्चित् श्रमः अपेक्ष्यते। कानिचन प्रकरणानि अध्येतव्यानि, अभ्यासः कर्तव्यः, तदनन्तरं सिद्ध्यति। अन्यः प्रश्नः अस्ति, where all does gunadesha come? Where shap pratyaya is included? Gunaha kutra kutra bhavati? सार्वधातुक अर्धधातुकयोः पुगन्तलघुपथस्य च इति सूत्रद्वयं गुणस्य सर्वेषु प्रत्ययेषु परेषु तेषां प्रसक्तिः अस्ति. So it is possible to have guna for all pratyayas because it is a blanket one. धातोः ये प्रत्ययाः ते द्विविधाः एव, सार्वधातुकाः अथवा अर्धधातुकाः। उभयोः प्रत्यययोः परयोः गुणः भवितुम् अर्हति। कुत्र न भवति? यदि निषेधः अस्ति तर्हि न भवति, अन्यत्र सर्वत्र भवितुम् अर्हति। अतः णिच् प्रत्यये परे गुणः भवति, विकरण प्रत्ययेषु शप् प्रत्यये परे गुणः भवति। अग्रे अद्य वयं पश्यामः तिङ् प्रत्यये परे ये पित् प्रत्ययाः टिप् सिप् मिप् तेषु परेषु अपि गुणः भवति। इदानीम् अग्रे आर्धधातुकलकारेषु ये विकरणाः भवन्ति, स्य विकरणः, तास् विकरणः, सर्वत्र गुणः भवति। यः कोऽपि प्रत्ययः अस्ति, धातोः विहितः प्रत्ययः, तत्र गुणस्य सम्भवः अस्ति। किन्तु भवति वा न वा इति अग्रे प्रत्ययं दृष्ट्वा, यदि प्रत्ययः सार्वधातुकप्रत्ययः तर्हि पित् चेदेव गुणः भवति, यदि प्रत्ययः आर्धधातुकप्रत्ययः तर्हि गुणः भवति। कित् न भवेत्, यत्र गुणनिषेधः नास्ति तत्र गुणः भवति। एतावता यदधीतं तत्र णिच् प्रत्यये परे सम्भवः अस्ति चेत् गुणः भवति, शप् प्रत्यये परे गुणः भवति। अद्य पश्यामः तिप् सिप् मिप् एतेषु प्रत्ययेषु परेषु अपि गुणः भवति। लट्लकार प्रत्ययेषु त्रिपादीकार्याणि कानि इति अपरः प्रश्नः। एतावता यदधीतं तत्र ससजुषोरुः खरवसानयोर्विसर्जनीयः इति त्रिपादीकार्याणि। हलि च इति दिवादिगणे यः दीर्घविधायकं सूत्रम् अस्ति तत् त्रिपाद्याम् अस्ति। णत्वम् अट्कुप् वाङ्नुम्यवायेपि इत्यनेन णत्वं भवति चेत् तत्तु त्रिपादीकार्यम् अस्ति। अन्यत् किम् अस्ति? दट् इस् आल् वी हेव् सीन्। किन्तु मध्ये मध्ये आगच्छति, अतः किं किं त्रिपादीकार्यम् इति तथा स्मर्तुं न शक्यते। सूत्रस्य संख्यान् दृष्ट्वा एतत् त्रिपादीकार्यम् इति जानीमः। किन्तु तदेव ऋत्वं, विसर्गः, णत्वं, षत्वं, हल् सन्धि सूत्राणि त्रिपाद्यां भवन्ति सामान्यतः। तत्र देर् इस् अ Excel sheet which is shared in the folder. So तत्र त्रिपादीकार्याणाम् एतदस्ति इति रमा भगिनी वदति, तत्र एकवारं पश्यन्तु। अष्टमगणे अपि गुणः भवति वा यत्र उ प्रत्ययः इति? भवति। यदि धातौ, see, guna depends on two things. One is it depends on the pratyaya. The other is it depends on the dhatu itself. First, the dhatu has to be iganta or laghupadha. So igantaha dhatuhu laghupadha, tatrapi laghu igupadha. So either I, U or R in the upadha, or ikara, ukara, rikara at the end of the dhatu. तदस्ति चेत् तदा गुणस्य प्रसक्तिः। प्रत्ययः if the pratyaya allows. So अष्टमगणे उ विकरणः
तस्मिन् परे गुणः भवितुम् अर्हति किन्तु अस्माभिः यद् धातुद्वयं दृष्टं तनु धातुः सनु धातुः तत्र गुणस्य प्रसक्तिः नास्ति उभौ अपि igantau na and there is no ikara or ukara in the upadha. So for those two dhatus there is no guna when followed by ukara pratyaya tanadikribhya uhu. But if it is possible guna will happen. Astu agre gacchamaha. So adyatana varge vayam अग्रे गच्छामः लट्लकारे इदानीं चतुर्षु गणेषु रूपं कथं भवति इति ज्ञातम् अदन्तेषु गणेषु इदानीम् अनदन्तेषु गणेषु गणत्रयम् अद्य पश्यामः तृतीयगणः पञ्चमगणः अष्टमगणः इति तत्र तृतीयगणः जुहोत्यादिगणः अत्र अभ्यस्तम् अङ्गम् इति जानीमः सो तत्र धातुद्वयम् अस्ति हु धातुः भी धातुः उभयत्रापि शप् विकरणः भवति श्लौ इत्यनेन शपः लुक् भवति ततः द्वित्वं भवति जुहोत्यादिभ्यः श्लुः इत्यनेन लुक् भवति जुहोत्यादिभ्यः श्लुः इत्यनेन श्लु इति लोपः भवति श्लौ इति द्वित्वं भवति द्वित्वे कृते अभ्यासकार्याणि भवन्ति हु इत्यस्ति हु हु अभ्यासे चर्च इत्यनेन हकारस्य झकारादेशः झु हु तदनन्तरं कुहोश्चुः इत्यनेन झुत्वम् अतः झु हु अभ्यासे चर्च इत्यनेन झकारस्य जकारादेशः जु हु इति अङ्गम् उकारान्तम् अङ्गम्. So it is very important to recognize the anga. Atra ukarantam angam asti. Bhi dhatoh shab vikaranaha juhotyadibhya shluhu tataha shlau iti dvitvam bhi hrasvaha ityanena bhi abhyase charcha ityanena chartve bhi iti bhavati. So ju hu iti ukarantam angam bhi iti ईकारान्तम् अङ्गम् अस्ति. Okay. So उभौ अपि धातु परस्मैपदिनौ अतः परस्मैपदप्रत्ययाः एव भवन्ति. के प्रत्ययाः ति तः अति अङ्गम् अभ्यस्तमस्ति इत्यतः अदभ्यस्ताद् इत्यनेन अदादेशः ति तः अति सीथः थ मी वहमः इति प्रत्ययाः सन्ति. So अङ्गम् उकारान्तम् इकारान्तं वा अस्ति प्रत्ययाः एवं सन्ति. इदानीम् अङ्गस्य प्रत्ययस्य योजनं कथं भवति इति पश्यामः. तत्र सामान्यकार्याणि पित् प्रत्ययाः इतः परं पित् अपित् इति भेदः सम्यक् ज्ञातव्यः. पित्सु प्रत्ययेषु पित् प्रत्ययाः त्रयः एव तिप् सिप् मिप् अन्ये सर्वेपि अपित् प्रत्ययाः. सो पित्सु प्रत्ययेषु सार्वधातुक अर्धधातुकयोः सूत्रं पूर्वमेव अधीतम् इदानीमेव उक्तम् इगन्तस्य अङ्गस्य अङ्गम् उकारान्तमस्ति ईकारान्तमस्ति उभयमपि इगन्तम् सार्वधातुक प्रत्यये परे प्रत्ययः सार्वधातुकः अतः अङ्गस्य गुणः भवति. इकारस्य एकारः उकारस्य ओकारः गुणः कुत्र भवति पित्सु प्रत्ययेषु परेषु भवति. सो जुहु ति हु इति उकारस्य ओकारे जुहोति जुहोसि जुहोमि. भी धातोः गुणे बिभेति इकारस्य एकारः गुणः. सो बिभेति बिभेसि बिभेमि एवं गुणः भवति इगन्तस्य अङ्गस्य पित्सु प्रत्ययेषु परेषु एव. अपित्सु प्रत्ययेषु किं भवति इति चेत् तत्र एरनेकाचो असंयोगपूर्वस्य इति सूत्रमस्ति. बहु मुख्यं सूत्रं. यत्र इकारान्तम् अङ्गम् अस्ति तत्र वस्तुतः क्रमः यत्र इकारान्तम् अङ्गम् अस्ति अग्रे अजादि प्रत्ययः अस्ति. तत्र वस्तुतः इ प्लस अच् सामान्यतः इको यणचि इत्यनेन यणादेशः प्राप्नोति.
the normal sandhi we would do is iko enachi. Kintu iko enachi ityasya apavada rupena सूत्रद्वयं सर्वदा स्मर्तव्यं धातूनां प्रत्यय निष्पत्तौ. एकमस्ति अचिष्णुधातुभ्रुवां युवोर् इयङ् उमङौ एरनेकाचो असंयोगपूर्वस्य इति सूत्रद्वयं. So अचिष्णुधातुभ्रुवां युवोर् इयङ् उमङौ इति प्रथमं सूत्रं. So 6-4-77. 6-4 इत्युक्ते अङ्गकार्यं varnat angam baliyah. So an angakarya is always stronger than varnakarya. Therefore, this sutra is an apavada to yan sandhi. Iko yanachi ityanena yanadeshe prapte achi pare nimittam samanam. Achi pare yvoho ikara ukara yoho kim bhavati iyang उवङ् इति आदेशः भवति. अजादि प्रत्यये परे इकार उकारयोः इयङ् उवङ् इति आदेशः. इयङ् इत्यत्र इय् इति आदेशः. ङकारस्य इत्संज्ञा अस्ति, अकारः उच्चारणार्थः. So the actual आदेश by अचिष्णु धातु भ्रुवाम is इय् and उव्. इकारस्य इय् उकारस्य उव् कुत्र भवति अचि परे. And there is one more condition, श्नु धातु भ्रुवाम. सः इकारः उकारो वा कुत्र भवेत् इति चेत् श्नु. श्नु इति प्रत्ययः. स्वादिभ्यः श्नुः. श्नु प्रत्ययस्य यः उकारः अथवा धातोः उकारः अथवा भ्रू शब्दस्य उकारः. भ्रू शब्दस्य विषये अत्र नास्ति. भ्रूः भ्रुवौ भ्रुवः सुबन्तः प्रातिपदिकं भ्रू इति. तस्य सुप्रत्यये परे भ्रू औ भ्रुवौ तत्र उव् इति उवङादेशः भवति. इदानीम् अस्माकं प्रसक्तं तु श्नु प्रत्ययः अथवा धातुः. धातौ इकारः उकारो वा अस्ति चेत् अजादि प्रत्यये परे इयङ् उवङ् आदेशः भवति इति सूत्रस्य अर्थः. सो आप्नुवन्ति बहु प्रसिद्धं. शक्नुवन्ति आप्नुवन्ति. शक्नु आप्नु इत्यत्र श्नु प्रत्ययः अस्ति. अन्ति इति प्रत्ययः जानीमः. आप्नु प्लस् अन्ति इत्यस्ति चेत् तत्र यणादेशं बाधित्वा उवङादेशः भवति. सो वी गेट आप्नुवन्ति, शक्नुवन्ति, प्राप्नुवन्ति. सर्वत्रापि अचिष्णु धातु भ्रुवाम युवोर् इयङ् उवङौ इत्यनेन भवति. अन्यत्र धातोः इवर्णः उवर्णः अस्ति चेदपि भवति. सो धीयति. धी इति धातुः श इति तुदादिगणस्य प्रत्ययः ति. सो धी अति. सो अत्रापि इयङादेशः भवति. सो अचिष्णु धातु भ्रुवाम युवोर् इयङ् उवङौ इति यणादेशस्य इको एणचि इत्यस्य अपवादः. ओके. बट अस्य पुनः अपवादरूपेण अन्यत् सूत्रमस्ति एरनेकाचो असंयोगपूर्वस्य. सो एरनेकाचो असंयोगपूर्वस्य is an apavada to अचिष्णु धातु भ्रुवाम. It brings back yan for very specific cases. एतत् स्मर्तव्यम्. इको एणचि इति सामान्य सूत्रं. यत्र कुत्रापि इक्वर्णः अज्वर्णः अस्ति चेत् इको एणचि इत्यस्य प्रवृत्तिः भवति. तत्र विशिष्य धातोः इकारः उकारः अथवा श्नु प्रत्ययस्य उकारः अस्ति चेत् अग्रे अजादि प्रत्ययः अस्ति चेत् अचिष्णु धातु भ्रुवाम युवोर् इयङ् उवङौ इत्यनेन इयङ् उवङ् प्राप्नोति. तत्र पुनः a further subset of that एरनेकाचो असंयोग पूर्वस्य. एहे एहे इवर्णान्तस्य अनेकाचः असंयोग पूर्वस्य. So अत्र it has a lot of conditions. एरनेकाचो असंयोग पूर्वस्य. First is it should be इकारन्त. Second अंगम अनेकाच भवेत्. अनेकाच यत्र
एकात् अधिकम् अच् विद्यते. सो अङ्गम् अनेकाच् अस्ति चेत्, अङ्गम् इवर्णान्तम् अस्ति चेत्, अनेकाच् अस्ति चेत् असंयोगपूर्वः, तत्र इकारात् पूर्वं संयोगः नास्ति चेत्. So please remember, it's a very important sutra and important to understand. It's not difficult, it just has very specific conditions. It is an apavada to iyang uvang. So anekach angam ivarnantam tatra ivarnat purvam sanyogaha nasti chet tatra punaha yanadeshah bhavati. This yan is an apavada to iyang. सामान्यतः इको यणचि इत्यनेन यः यणादेशः विधीयते तत् वर्णकार्यम्. तदपेक्षया अचिष्णुधातुभ्रुवाम् इति सूत्रेण इयङ् आदेशः उवङ् आदेशो वा बलवत्, because it is an angakarya. As an apavada to angakarya, this is also an angakarya. This will override अचिष्णुधातुभ्रुवाम्. उदाहरणं पश्यामः. अस्माकमेव वस्तुतः इदानीम् अत्र अस्माभिः भी धातुः अस्ति. बि भी इति अङ्गम्. सो इफ् वी लुक् एट् अवर् अङ्ग, सो अङ्गम् अस्ति बि भी. सो अत्र सर्वमपि अस्ति. आदौ इवर्णान्तम् अस्ति. भी इति इवर्णान्तम् अङ्गम् अस्ति. अनेकाच्, अत्र अच् द्वयम् अस्ति. बि इत्यत्र एकम्, भी इत्यत्र एकम्. एवम् अनेकाच् इवर्णान्तं संयोगः नास्ति. अतः अत्र when we have बिभी and अति, अति इति बहुवचन प्रत्ययः, सो अजादौ प्रत्यये परे एरनेकाचो असंयोगपूर्वस्य इत्यनेन यणादेशः भवति बिभ्यति. सो बिभी अति बिभ्यति. So we cannot apply iko enachi because it is a varnakarya overruled by achishnu dhatu bhruvam. Tasya punaha apavadattvena eranekacho asanyoga purvasya ityanena yanadeshah bhavati. So pitsu pratyayeshu gunaha bhavati, apitsu pratyayeshu guna nishedhah asti. Tatra eranekacho asanyoga purvasya ityanena yanadeshah bhavati. So एरनेकाचो असंयोगपूर्वस्य इत्यनेन इकारान्तस्य अङ्गस्य यण् भवति अजादौ प्रत्यये परे. अस्माकम् इदानीं बिभी इति अङ्गम् इकारान्तम् अस्ति, अनेकाच् अस्ति, असंयोगपूर्वः अपि अस्ति. अतः अपित् अजादि प्रत्ययः अस्ति चेत् अनेन यण् भवति इकारान्तस्य एव. एरनेकाचो असंयोगपूर्वस्य इति सूत्रम् इवर्णान्तस्य एः इकारस्य इकारान्तस्य इत्यर्थः. अनन्तरम् अन्यदपि सूत्रमस्ति समानसरणौ हु श्नुवोः सार्वधातुके. विशिष्य हु धातुः, हु धातोः अङ्गस्य यण् भवति अजादौ सार्वधातुके. So both our dhatus, hu dhatu and bhi dhatu, are covered by these. Ajadi apit pratyaye bhi ityasya eranekacho asanyoga purvasya iti sutrena, hu ityasya hushnumo sarvadhatuke iti sutrena cha yanadeshah bhavati. Pit pratyaye gunaha apitsu ajadi pratyaye pare yanadeshah bhavati. अन्यनेकं सूत्रं बहु सामान्यं सूत्रं, प्रायः सर्वैः ज्ञातं स्यात्. आदेशप्रत्यययोः षत्वविधायकेषु सूत्रेषु बहु प्रसिद्धं बहु मुख्यम् इदं सूत्रम्. षत्वं रामेषु गौरीषु इत्यादिषु यत्र षत्वं भवति, सकारस्य षकारादेशः, तत्र सूत्रमस्ति आदेशप्रत्यययोः. षत्वं सर्वमपि त्रिपाद्यामस्ति. तत्र अपदान्तस्य मूर्धन्यः इति अधिकारः. मूर्धन्यशकारः आदेशत्वेन भवति. कदा भवति? इण् कोः, इण् कवर्गाभ्यां परस्य. इण् इत्युक्ते
इकारादारभ्य लण् पर्यन्तम् इ उ ऋ ऋ ल ए ओ ऐ औ ह य व र ल लण् पर्यन्तमपि इण् प्रत्याहारः कु इति कवर्गः सो इण् वर्णः कवर्गः वा अस्ति चेत् तस्मात् परस्य सकारस्य षकारादेशः भवति कदा भवति सः सकारः प्रत्ययावयवः अस्ति चेत् अथवा आदेशः अस्ति चेत् आदेशः इदानीं मास्तु प्रत्यये सकारः अस्ति चेत् यथा सप्तमी विभक्तौ सु इति प्रत्ययः रमासु तत्र रमा इत्यत्र आकारः अस्ति सः इण् वर्णः न अतः षत्वं न भवति अन्यत्र सर्वत्र रामे षु हरि षु गुरु षु गोषु अन्यः यः कोऽपि स्वरः अस्ति चेत् अकारं विहाय सर्वे स्वराः इण् प्रत्याहारे अन्तर्भवन्ति अतः सर्वत्रापि षत्वं भवति एवं कवर्गः भिषक्षु भिषक् सु इत्यस्ति चेत् सकारस्य षत्वं भवति भिषक्षु इति एवं प्रत्ययस्य सकारः वाक्षु तत्र वाक् सु कवर्गः अस्ति अतः सकारस्य षकारः एवं पठिष्यति तत्र पठि इति अङ्गं स्य इति विकरणप्रत्ययः तत्र सकारस्य षकारः भवति बहुत्र भवति आदेशप्रत्यययोः इति षत्वविधायकं बहु मुख्यं सूत्रम् इण् कवर्गाभ्यां परस्य सस्य शः भवति इति सूत्रार्थः कुत्र भवति इति अग्रे पश्यामः सो सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः एरनेकाचो संयोगपूर्वस्य हुष्णुमो सार्वधातुके अपित् अजादिप्रत्यये परे यण् सकारः अस्ति चेत् ततः पूर्वम् इण् वर्णः अस्ति चेत् आदेशप्रत्यययोः इत्यनेन षत्वम् एतानि सामान्यकार्याणि भी धातोः एकं विशिष्टं कार्यमस्ति भियो अन्यतरस्याम् भियः अन्यतरस्याम् विशिष्य भी धातोः एव भी धातोः वा इत् आदेशः सूत्रं पश्यामः चेत् इत् इद्दरिद्दस्य इत्यतः इत् इति आदेशः भवति भी धातोः विकल्पेन इत् इति आदेशः भवति कुत्र भवति हलादौ सार्वधातुके हलादौ किङ् इति सार्वधातुके किङ् इति अनुवर्तते सार्वधातुके हलि इत् इति सर्वम् अनुवर्तते भी धातुः किङित् सार्वधातुकम् सार्वधातुकम् अपित् इत्यनेन अपित् प्रत्ययाः सर्वेपि ङिद्वद् भवन्ति सो बेसिकली एनी अपित् प्रत्यय यदि हलादिः अस्ति तर्हि इत् इत्युक्ते ह्रस्व इकारः आदेशः भवति सो यू सी हियर भी धातुः लट्लकारः तस् प्रत्ययः तस् इति अपित् सार्वधातुकं ङिद्वद् भवति सो तत्र भी तस् इति स्थिते भी इत्यस्य भी ह्रस्व इकारः भवति दीर्घ इकारस्य ह्रस्व इकारः विकल्पेन भवति भियो अन्यतरस्याम् इत्यनेन ईकारस्य वैकल्पिकः ह्रस्वः भवति सो यू गेट टू फॉर्म्स बिभितः बिभीतः इति रूपद्वयं भवति भियो अन्यतरस्याम् इति विशिष्टं सूत्रम् we will go back and apply these slowly लट्लकार प्रत्ययाः एते सन्ति ति सि मि इति पित् प्रत्ययाः पित् प्रत्यये परे किं भवति हु धातुः जुहु इति अङ्गम् पित् प्रत्यये परे सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति अपित्सु अजादि प्रत्यये परे हुष्णुमोः सार्वधातुके इत्यनेन यण् आदेशः भवति हलादौ प्रत्यये जुहु हु धातोः किमपि कार्यं नास्ति
पित्सु प्रत्ययेषु गुणः अपित्सु अजादौ प्रत्यये परे हुष्णुवोः सार्वधातुके इति यण्। तर्हि किं भवति? जुहुति सार्वधातुक अर्धधातुकयोः इत्यनेन गुणे जुहोति उकारस्य ओकारः गुणः। जुहोति जुहुतः किमपि नास्ति, जुहुतः जुहु अति हुष्णुवो सार्वधातुके हू धातोः श्नु प्रत्ययान्तस्य च अजादौ सार्वधातुके परे यण् आदेशः भवति। सो उकारस्य वकारः। सो जुह्व अति जुह्वति जुहोति जुहुतः जुह्वति। जुहुसि सार्वधातुक अर्धधातुकयोः इत्यनेन गुणे जुहोसि। इदानीम् अत्र षत्वं भवति, बिकास् यू हाव् जुहो ओकारः अस्ति इण् वर्णः, तस्मात् परस्य प्रत्ययसकारस्य षत्वं भवति। सि इत्यत्र षि इति आदेशप्रत्यययोः इत्यनेन षत्वं भवति। जुहोषि जुहुथः जुहुथ किमपि कार्यं नास्ति। जुहोमि सर्वत्र सार्वधातुक अर्धधातुकयोः इति गुणः। जुहोमि जुहुवः जुहुमः। सो किमपि कार्यं नास्ति। श्रूयते वा? Was my audio lost? Okay. अवगतम्? So tip sip mip एतेषु परेषु गुणः भवति. So जुहु becomes जुहो. Okay. So एतत्तु see इदानीं तु नूतनं स्यात्, but by the time you are through with तिङन्त प्रक्रिया, the moment you see tip sip mip, you should do guna. That it should become second nature. यतोहि तत्र त्रिषु स्थलेषु एव गुणः भवति, अन्यत्र न भवति सार्वधातुक लकारे. So जुहोति जुहोषि जुहोमि त्रिषु अपि गुणः। अत्र आदेशप्रत्ययोः इति षत्वम्। अन्यत्र अजादौ प्रत्यये हुष्णुवो सार्वधातुके इत्यनेन यण् आदेशः भवति। भुवनेश्वरी भगिनी, प्रश्नः अस्ति वा? न। Okay. So can we move ahead? For the other dhatu is bhi dhatuh, bibhi iti angam. So atra kim bhavati? Again tip sip mip eteshu pareshu gunaha ajadau apit sarvadhatuke एरनेकाचो असंयोगपूर्वस्य इत्यनेन यणादेशः। In addition हलादौ अपित् सार्वधातुके भियो अन्यतरस्याम् इत्यनेन ह्रस्व इकारादेशः विकल्पेन भवति। अन्यतरस्याम् इति उक्तत्वात् विकल्पेन भवति। सो बिभीति गुणे कृते बिभेति, बिभीसि गुणे कृते बिभेसि। अत्रापि इण् वर्णः अस्ति, अतः प्रत्ययसकारस्य षत्वं भवति। बिभेषि बिभेमि। तिप् सिप् मिप् गुणः बिभेति बिभेषि बिभेमि। सो अन्यत्र ह्रस्वः दीर्घः। सो बिभितः बिभीतः बिभिथः बिभीथः बिभिथ बिभीत सर्वत्रापि रूपद्वयम्। One of them has ह्रस्व, other has दीर्घ। ह्रस्व विधायकं सूत्रमस्ति भियो अन्यतरस्याम्। बिभी अति इत्यत्र एरनेकाचो असंयोगपूर्वस्य इत्यनेन यणादेशे ईकारस्य यकारः बिभ्य अति बिभ्यति। बिभेति बिभितः बिभीतः बिभ्यति। बिभेषि बिभिथः बिभीथः बिभिथ बिभीथ। बिभेमि बिभिवः बिभीवः बिभिमः बिभीमः। प्रश्नाः सन्ति वा? सो एवं तृतीयगणस्य द्वौ धातु, एकम् इकारान्तम् अपरम् उकारान्तम्। पित्सु गुणः
अपित्सु अजादिप्रत्यये यण् सूत्रद्वयेन भवति। अपित्सु हलादिषु भी धातोरेव भियो अन्यतरस्याम् इत्यनेन इत्वं भवति। दिस् इस् वेरी स्पेसिफिक् टु भी धातु, तत्तु स्मर्तव्यमेव। अग्रे गच्छामः। अग्रे पञ्चमगणस्य धातुं स्वीकुर्मः। सो शु धातुः, शु अभिशवे धात्वादेशः सः, सो वी हैव सु एंड स्वादिभ्य श्नुः इति श्नु विकरणः, सुनु इति अङ्गम्। एवमेव शिञ् बन्धने इति धातुः, सि श्नु सिनु। सो सुनु सिनु उभयमपि उकारान्तम् अङ्गमस्ति। उकारान्तं श्नु प्रत्ययान्तम् अङ्गम्। उभौ अपि धातु उभयपदिनौ, both of them are उभयपदीस्। सो उभयत्रापि परस्मैपदम् आत्मनेपदम् उभयं भवति। अत्र किं भवति? वस्तुतः इदानीमेव अधीतं, पित्सु प्रत्ययेषु गुणः भवति। उकारान्तम् अङ्गमस्ति, अतः पित्सु प्रत्ययेषु सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति। अपित्सु अजादि प्रत्ययेषु you again have hu shnuvoh sarvadhatuke. We saw hu for juhu, shnu shnu pratyayantasya angasya. Atra sunu sinu iti shnu pratyayantam angam ajadau sarvadhatuke yanadeshah bhavati. Shatvam adesha pratyayoho sarvamapi yadadhitam purvam tadeva bhavati. Ekah एकं सूत्रं विशिष्टमस्ति उवर्णान्त अङ्गानां लोपश्चास्यान्यतरस्यां म्वोः इति सूत्रमस्ति। म्वोः मकारे वकारे परे, when followed by a pratyaya which begins with makara or vakara, makaradau vakaradau va pratyये परे लोपः भवति। विकल्पेन लोपः, अन्यतरस्यां लोपः। कस्य? उतः प्रत्यये यः उकारः अस्ति। सो एरनेकाचो असंयोगपूर्वात् इत्यतः असंयोगपूर्वात् इत्यपि अनुवर्तते। सो असंयोगपूर्वः यः प्रत्ययान्त उकारः। सो प्रत्ययान्त उकारः कुत्र भवति? श्नु प्रत्यये भवति। तनादिक्रैभ्य उहु, तत्रापि उ इति प्रत्ययः अस्ति। सो प्रत्यये उकारः, ततः पूर्वं संयोगः न भवेत्। सुनु सिनु कुत्र उभयत्रापि संयोगः नास्ति। एवं तनु सनु अग्रे तनादिगणस्य यौ धातु, तत्रापि संयोगः नास्ति। सो प्रत्ययान्ते उकारः अस्ति चेत्, संयोगः नास्ति चेत्, मकारे वकारे च परे विकल्पेन लोपः भवति। सो we'll see chinu, like sunu you have chinu. So chinuva chinva ukarasya lopah. Chinuvaha chinvaha, chinumaha chinmaha, तनुवः तन्मः सर्वत्रापि उकारस्य विकल्पेन लोपः भवति। वकारादौ मकारादौ च प्रत्यये परे इति असंयोगपूर्वः यः प्रत्ययान्त उकारः तस्य मकारे वकारे च परे विकल्पेन लोपः भवति। सो एते प्रत्ययाः। सो द पित् प्रत्ययास् आर् ति सि मि, तत्र सार्वधातुक अर्धधातुकयोः इति गुणः भवति। अपित् अजादि प्रत्ययाः, wherever it is apit and ajadi, so anti इति परस्मैपदे आते अते आथे ए, so यत्र यत्र अजादि प्रत्ययः अस्ति तत्र हुष्णुवोः सार्वधातुके इति यण् भवति। वकारादि मकारादि प्रत्ययः अस्ति चेत् विकल्पेन उकारस्य लोपः भवति। लोपश्चास्यान्यतरस्यां वोः। So we have sunu sinu iti angam. So sunoti
सुनोषि सुनोमि, सिनोति सिनोषि सिनोमि। पित्सु प्रत्ययेषु गुणः। अपित्सु अजादि प्रत्यये यण्। सो सुनु अन्ति सुन्वन्ति, सुन्वाते सुन्वते सुन्वाथे सुन्वे। सर्वत्रापि यण्। एवं सिन्वन्ति सिन्वाते सिन्वते सिन्वाथे सिन्वे। व म अस्ति चेत् विकल्पेन उकारस्य लोपः। सो सुनुवः सुन्वः, सुनुमः सुन्मः, सुनुवहे सुन्वहे, सुनुमहे सुन्महे। अन्यत्र जस्ट सुनुतः सुनुथः सुनुथ, राइट। सो परस्मैपदे आत्मनेपदे उभयथा समानम्। सो पित्सु गुणः अपित् अजादि प्रत्ययः चेत् हुष्णुमोः सार्वधातुके इति यण् एंड वकार मकार प्रत्ययः अस्ति चेत् लोपश्चास्यान्यतरस्यां वोः इत्यनेन लोपः विकल्पेन लोपः भवति। किमर्थं रूपद्वयम् अस्ति? प्रयोगे रूपद्वयमपि श्रूयते। सो भाषायां रूपद्वयं both forms are in use in the language, अतः रूपद्वयम् अस्ति। हा, उत्तमः। The lopa doesn't apply for जुहु। किमर्थं न भवति? कोऽपि वक्तुं शक्नोति वा? जुहु इत्यत्र व म एतयोः परयोः लोपः न कृतः। किमर्थं? Can somebody guess? जुहु इत्यत्र किमर्थं कृतं? सूत्रार्थः अत्र अस्ति। असंयोगपूर्वः यः प्रत्ययान्त उकारः तस्य मकारे वकारे च परे विकल्पेन लोपः भवति। सो जुहु इत्यत्र किमर्थं न भवति? Nobody? You just have to check if all the conditions are satisfied. Satyam juhu iti abhyastam, but this sutra doesn't say anything about abhyastam. It doesn't prevent lopa for abhyasta. Samyak. Juhu ityatra ukaraha pratyayantah na. Juhu ityatra hu dhatoho ukaraha, na tu pratyayasya ukaraha. Atra shnu pratyayasya ukaraha. Shnu iti vikarana pratyayah. सुनु इत्यत्र प्रत्ययस्य उकारः, जुहु इत्यत्र धातोः उकारः। सो उकारः प्रत्ययान्तः भवति चेदेव भवति। एवमेव असंयोगपूर्वः बहु प्रसिद्धः धातुः अस्ति। बोथ दीस् कार्यास्, राइट, हुष्णुवोः सार्वधातुके इति यण् एंड आल्सो वह मह द लोपश्चास्यान्यतरस्यां वोः उभयत्रापि संयोगपूर्वः नास्ति। यत्र संयोगपूर्वः अस्ति उभयं न भवति। उदाहरणं शक्नु धातुः बहु प्रसिद्धः। शक् धातुः पञ्चमगणस्य। शक्नोति गुणः भवति। शक्नोति, शक्नोषि, शक्नोमि। शक्नुतः, शक्नुवन्ति। अत्र यण् न भवति। किमर्थं? शक्नु इत्यत्र संयोगः अस्ति, ककार नकार संयोगः। अतः अचिष्णु धातु भ्रुवाम् इत्यनेन उवङ् आदेशः भवति। शक्नुवन्ति। शक्नोषि, शक्नुतः, शक्नुथ, शक्नोमि, शक्नुवः। तत्र शक्नुमः इति लोपः न भवति। यतोहि हुष्णुव सार्वधातुके एरनेकाचो असंयोगपूर्वस्य लोपश्चास्यान्यतरस्यां वोः सर्वत्रापि असंयोगपूर्वस्य इति निर्बन्धः अस्ति। यत्र संयोगः अस्ति तत्र यणादेशः न भवति, उकारलोपः अपि न भवति। अवगतम्? Any other questions? I lost my questions pen. श्नु प्रत्ययस्य उकारः असंयोगपूर्वः अस्ति चेत् इति नियमः। सो श्नु प्रत्ययस्य उकारः चेत् असंयोगपूर्वः अस्ति चेत्
हुष्णुमो सार्वधातुके इति यण् भवति लोपश्चास्यान्यतरस्यां वोः इत्यनेन लोपः भवति शक्नु इत्यत्रापि श्नु प्रत्ययस्य उकारः किन्तु तत्र संयोगपूर्वः अस्ति इत्यतः एतत् सूत्रद्वयमपि न प्रवर्तते हु इत्यत्र प्रत्ययस्य उकारः न अतः लोपः न भवति हुष्णुमो सार्वधातुके इति तु विशिष्य हु धातुः निर्दिष्टः इत्यतः भवति ओके सो रूपाणि अत्र सन्ति सुनोति सुनुतः सुन्वन्ति सुनु अन्ति यणादेशः सुनोषि सुनुतः सुनुथ सुनोमि सुनुवः सुन्वः सुनुमः सुन्मः एवं सुनुते अत्र दिस् इस् नाट् ग्रीन् सॉरी अत्र एते पित् प्रत्ययाः न परस्मैपदे एव तिप् सिप् मिप् इति पित् प्रत्ययाः आत्मनेपदे एतेषां पित्वं नास्ति अतः गुणः न भवति सॉरी क्षम्यताम् there was something wrong so सुनुते पित् नास्ति अतः गुणः न भवति सुन्वाते सुन्वते अजादित्वात् हुष्णुमो सार्वधातुके इति यण् सुनुषे अत्र गुणः नास्ति षत्वं तु भवति बिकॉज इट इज उकार इण् इण् कवर्गाभ्यां परस्य सकारस्य षत्वं भवति सुनुषे सुन्वाते सुनुध्वे सुन्वे सुनु ए हुष्णुमो सार्वधातुके इति यण् सुनुवहे सुन्वहे सुनुमहे सुन्महे लोपश्चास्य अन्यतरस्यां वोः इत्यनेन लोपः विकल्पेन भवति अन्तिमः अष्टमगणः चिन्ता मास्तु अत्र विशिष्य किमपि नास्ति देयर आर नो न्यू सूत्रस् सो डोंट वरी वी विल जस्ट फिनिश इट बिकॉज इट्स वेरी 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 सिमिलर टू फिफ्थ गण अत्रापि उकारान्तम् अङ्गम् तनु सनु उकारान्तम् अङ्गम् प्रत्ययस्यैव उकारः अतः यद् पूर्वमुक्तं तत् सर्वं भवति एक्सेप्ट हुष्णुमो सार्वधातुके why this is not श्नु अतः हुष्णुमो सार्वधातुके इत्यनेन यण् न भवति पित्सु प्रत्ययेषु सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति अपित्सु इको एणचि इत्यनेन यण् भवति we go back to the usual इको एणचि neither अचिष्णु धातु भ्रुवां nor एरनेकाचोसंयोग पूर्वस्य और हुष्णुमो सार्वधातुके आर एप्लीकेबल why हुष्णु इट्स वेरी स्पेसिफिक अचिष्णु धातु भ्रुवाम इत्यपि न भवति why it says श्नु और धातु द उकारः तत्र श्नु प्रत्ययस्य भवेत् अथवा धातोः भवेत् अत्र उकारः धातोः नास्ति श्नु प्रत्ययस्य अपि नास्ति अतः अचिष्णु धातु भ्रुवाम इत्यस्यापि प्रसक्तिः नास्ति इको एणचि इत्यनेन यण् भवति षत्वं प्रसक्तिः यत्र अस्ति तत्र भवति सो देयर इज नथिंग डिफरेंट लोपश्चास्यान्यतरस्यां वोः इत्यपि भवति यतोहि प्रत्ययस्य उकारः दिस सूत्र डज नॉट स्पेसिफाई विच प्रत्यय प्रत्ययान्तः उकारः अस्ति चेत् भवति अतः पूर्वत्र अत्र रूपे भेदः नास्ति केवलं सूत्रे भेदः तत्र हुष्णुमो सार्वधातुके इत्यनेन यण् भवति अत्र इको एणचि इत्यनेन यण् भवति तावानेव भेदः अन्यः कोऽपि भेदः नास्ति सो तनु सनु अत्रापि उभयपदिनौ धातु सो तनोति तनोषि तनोमि सनोति सनोषि सनोमि पित्सु प्रत्ययेषु गुणः तन्वन्ति तन्वाते तन्वते तन्वाथे तन्वे इको एणचि इत्यनेन यण् व म तनुवः तन्वः तनुमः तन्मः तनुवहे तन्वहे तनुमहे तन्महे सर्वत्र लोपश्चास्यान्यतरस्यां वोः इत्यनेन विकल्पेन उकार लोपः सो तनोति तनोषि तनोमि तन्वन्ति यण् लोपः so everything is the same except हुष्णुमो सार्वधातुके and इको एणचि
Okay. So अत्र प्रक्रियालेखनस्य क्रमः उदाहरणार्थं निर्दिष्टः. You already know there is nothing special in this. So it is just showing which is the way to write the prakriya. So you can see it. Slides aham upload karomi. Tatra pashyantu. Atra santi sapta padani tesham nishpattihi lekhaniya. If possible, these are all special dhatus. Please write as much as possible and practice. पुनः पुनः प्रतिवर्गं तदेव उच्यते. यथाशक्ति अभ्यासं कुर्वन्तु इति. एतेषां तु विशिष्य कुर्वन्तु. प्रश्नाः सन्ति वा? Any questions? नूतनसूत्राणि सन्ति. तेषां स्मरणे प्रयत्नः कर्तव्यः. स च अभ्यासवैराग्याभ्यां यथा कृष्णः तत्र वदति सर्वत्रापि सः एक एव मार्गः. अभ्यासः अत्रैव रागः अन्येषु विषयेषु विरागः अस्ति चेत् सुलभतया सिद्ध्यति. येनाक्षरसमावन्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.